ओम नमो भगवते रुद्राय। ओम ध्यानम् अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्टप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एषो रुद्रो देवता। नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः। ओम ध्यानम् आपाताळनवस्थलान्तभुवन ब्रह्माण्डमाविस्फरज्योति स्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमे समनिसं रुद्रानुवाकां जपन् ध्याये दीप्सितसिद्धये ध्रुवपदं विप्रोभिषं चेच्छिवं ब्रह्माण्डव्याप्तदेहाभसितः हिमरुचा भासामानभुजङ्गैः कण्ठे कालाः कवर्दाः कलितशशिकलाचण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालासु ललिता वपुषवशाम्भवामूर्ति भेदाः रुद्रा श्रीरुद्रसूक्तप्रकटविभवान प्रयच्छन्तु सौख्यम्। ओम संच मे मयच्च मे प्रियंच मे अनुकामच्च मे कामच्च मे सौमनसच्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे अशश्च मे भगञ्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविञ्च मे ज्ञाप्त्रं च मे शूश्च मे प्रसूच्च मे क्षीरं च मलयं च मे ऋतं च म अमृतं च मे ऐक्ष्मं च मे अनामयश्च मे जीवातुश्च मे दीर्घायत्वं च मे अनमित्रं च मे अभयं च मे सुगं च मे सेनं च मे सुषा च मे सुदिनं च मे। ओम शांति शांति शांतिः। हरिः ओम। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यवभूतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषु शिवतमा शिवं बभूव ते धनुः शिवा शरव्याया तव तया नो रुद्रं मृडया। या ते रुद्र शिवा तनूरघोरा पापकासिनी तया नस्तनुवाशं तमया गिरिशं ताभिचाकसी। यामिषं गिरिशं तहस्ते बिभिष्यस्तवे शिवां गिरित्रतां कुरु माहि गंसीः पुरुषं जगत्। शिवेन वचसा त्वा गिरिसाच्छा वधामसि यथा नः सर्वमिज्जगद यक्ष्मगं सुमना असतु अध्यवोचद दिवक्त प्रथमो धैर्योऽभिषक् आहि गंस सर्वा आं जम्बय सर्वा आचुयातु धान्यः असो यस्त्राम्रो अरुणौत बभ्रुस्सु मङ्गलः एचेमागं रुद्रा अभितो दिक्षुः सिता सहस्रसो वैशाखं हेड ईमहे असो यो वसत्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृसन्न दृसन्नु दहार्यः उतैनं विश्वाभूतानि दृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे उधा अधोये अस्य सत्त्वानोऽहं तेभ्यो करं नमः। प्रमुञ्च धन्वनस्तमभयोरार्नियोज्यां याश्च ते हस्त इषवः पराता भगवो वप अवतच्च धनुस्वगं सहस्राक्षसतेषु दे निशीरशल्यानामुखा शिवो नश्युमना भव विद्युं धनुक्कबर्धिनो विशल्यो बाणवागम् उत अनिसन्नस्येषव आपुरस्य निषङ्गदिः याते हेतुन्मीडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्तु मयक्ष्मया परिं भुजा। नमस्ते अस्त्वायुधाय नातताय दृष्टवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतुरस्वानुडक्तु विश्वतः अदोय इषुदिस्तवारे अस्मिन्निदेहितं। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां